श्रीशनिरक्षास्तवः। श्रीनारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः। धीरः सनश्चरस्येमं चकारस्तवमुत्तमम्। शिरो मे भास्करिः पातु भालं छायासुतोऽवतु। कोटराक्षो दृशौ पातु शिखी कण्ठनिभः श्रुते। घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु। स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु। सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु। ग्रहराजः कटिं पातु सर्वतो रविनन्दनः। पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः। रक्षामेतां पठे नित्यं शौरिर्नाम बलैर्युतम्। सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः। श्रीनारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः। धीरः सनश्चरस्येमं चकारस्तवमुत्तमम्। शिरो मे भास्करिः पातु भालं छायासुतोऽवतु। कोटराक्षो दृशौ पातु शिखी कण्ठनिभः श्रुते। घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु। स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु। सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु। ग्रहराजः कटिं पातु सर्वतो रविनन्दनः। पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः। रक्षामेतां पठे नित्यं शौरिर्नाम बलैर्युतम्। सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः। श्रीनारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः। धीरः सनश्चरस्येमं चकारस्तवमुत्तमम्। शिरो मे भास्करिः पातु भालं छायासुतोऽवतु। कोटराक्षो दृशौ पातु शिखी कण्ठनिभः श्रुते। घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु। स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु। सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु। ग्रहराजः कटिं पातु सर्वतो रविनन्दनः। पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः। रक्षामेतां पठे नित्यं शौरिर्नाम बलैर्युतम्। सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः। श्रीनारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः।
धीरः सनश्चरस्येमं चकारस्तवमुत्तमम् शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखी कण्ठनिभः श्रुते घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्षामेतां पठे नित्यं शौरिर्नाम बलैर्युतम् सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः श्रीनारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः सनश्चरस्येमं चकारस्तवमुत्तमम् शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखी कण्ठनिभः श्रुते घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्षामेतां पठे नित्यं शौरिर्नाम बलैर्युतम् सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः श्रीनारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः सनश्चरस्येमं चकारस्तवमुत्तमम् शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखी कण्ठनिभः श्रुते घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्षामेतां पठे नित्यं शौरिर्नाम बलैर्युतम् सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः श्रीनारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः सनश्चरस्येमं चकारस्तवमुत्तमम् शिरो मे भास्करिः पातु भालं छायासुतोऽवतु
कोटराक्षो दृशौ पातु शिखी कण्ठनिभः श्रुते घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्षामेतां पठे नित्यं शौरिर्नाम बलैर्युतम् सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः। श्रीनारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः सनश्चरस्येमं चकारस्तवमुत्तमम् शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखी कण्ठनिभः श्रुते घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्षामेतां पठे नित्यं शौरिर्नाम बलैर्युतम् सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः। श्रीनारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः सनश्चरस्येमं चकारस्तवमुत्तमम् शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखी कण्ठनिभः श्रुते घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्षामेतां पठे नित्यं शौरिर्नाम बलैर्युतम् सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः। श्रीनारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः सनश्चरस्येमं चकारस्तवमुत्तमम् शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखी कण्ठनिभः श्रुते घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु
स्कन्धौ संवर्तकः पातु, भुजौ मे भयदोऽवतु। सौरिर्मे हृदयं पातु, नाभिं शनैश्चरोऽवतु। ग्रहराजः कटिं पातु, सर्वतो रविनन्दनः। पादौ मन्दगतिः पातु, कृष्णः पात्वखिलं वपुः। रक्षामेतां पठे नित्यं, शौरिर्नाम बलैर्युतम्। सुखे पुत्रे चिरायुश्च, स भवेन्नात्र संशयः। श्रीनारद उवाच ध्यात्वा गणपतिं राजा, धर्मराजो युधिष्ठिरः। धीरः सनश्चरस्येमं, चकारस्तवमुत्तमम्। शिरो मे भास्करिः पातु, भालं छायासुतोऽवतु। कोटराक्षो दृशौ पातु, शिखी कण्ठनिभः श्रुते। घ्राणं मे भीषणः पातु, मुखं बलिमुखोऽवतु। स्कन्धौ संवर्तकः पातु, भुजौ मे भयदोऽवतु। सौरिर्मे हृदयं पातु, नाभिं शनैश्चरोऽवतु। ग्रहराजः कटिं पातु, सर्वतो रविनन्दनः। पादौ मन्दगतिः पातु, कृष्णः पात्वखिलं वपुः। रक्षामेतां पठे नित्यं, शौरिर्नाम बलैर्युतम्। सुखे पुत्रे चिरायुश्च, स भवेन्नात्र संशयः। श्रीनारद उवाच ध्यात्वा गणपतिं राजा, धर्मराजो युधिष्ठिरः। धीरः सनश्चरस्येमं, चकारस्तवमुत्तमम्। शिरो मे भास्करिः पातु, भालं छायासुतोऽवतु। कोटराक्षो दृशौ पातु, शिखी कण्ठनिभः श्रुते। घ्राणं मे भीषणः पातु, मुखं बलिमुखोऽवतु। स्कन्धौ संवर्तकः पातु, भुजौ मे भयदोऽवतु। सौरिर्मे हृदयं पातु, नाभिं शनैश्चरोऽवतु। ग्रहराजः कटिं पातु, सर्वतो रविनन्दनः। पादौ मन्दगतिः पातु, कृष्णः पात्वखिलं वपुः। रक्षामेतां पठे नित्यं, शौरिर्नाम बलैर्युतम्। सुखे पुत्रे चिरायुश्च, स भवेन्नात्र संशयः। श्रीनारद उवाच ध्यात्वा गणपतिं राजा, धर्मराजो युधिष्ठिरः। धीरः सनश्चरस्येमं, चकारस्तवमुत्तमम्। शिरो मे भास्करिः पातु, भालं छायासुतोऽवतु। कोटराक्षो दृशौ पातु, शिखी कण्ठनिभः श्रुते। घ्राणं मे भीषणः पातु, मुखं बलिमुखोऽवतु। स्कन्धौ संवर्तकः पातु, भुजौ मे भयदोऽवतु। सौरिर्मे हृदयं पातु, नाभिं शनैश्चरोऽवतु।
ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्षामेतां पठे नित्यं शौरिर्नाम बलैर्युतम् सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः। श्रीनारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः सनश्चरस्येमं चकारस्तवमुत्तमम् शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखे कण्ठनिभः श्रुते घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्षामेतां पठे नित्यं शौरिर्नाम बलैर्युतम् सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः। श्रीनारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः सनश्चरस्येमं चकारस्तवमुत्तमम् शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखे कण्ठनिभः श्रुते घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्षामेतां पठे नित्यं शौरिर्नाम बलैर्युतम् सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः। श्रीनारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः सनश्चरस्येमं चकारस्तवमुत्तमम् शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखे कण्ठनिभः श्रुते घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः
रक्षामेतां पठे नित्यं शौरिर्नाम बलैर्युतम् सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः। श्रीनारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः सनश्चरस्येमं चकारस्तवमुत्तमम्। शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखे कण्ठनिभः श्रुते। घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु। शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः। पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः। रक्षामेतां पठे नित्यं शौरिर्नाम बलैर्युतम् सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः। श्रीनारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः सनश्चरस्येमं चकारस्तवमुत्तमम्। शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखे कण्ठनिभः श्रुते। घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु। शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः। पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः। रक्षामेतां पठे नित्यं शौरिर्नाम बलैर्युतम् सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः। श्रीनारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः सनश्चरस्येमं चकारस्तवमुत्तमम्। शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखे कण्ठनिभः श्रुते। घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु। शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः। पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः। रक्षामेतां पठे नित्यं शौरिर्नाम बलैर्युतम् सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः।
श्रीनारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः सनश्चरस्येमं चकारस्तवमुत्तमम् शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखी कण्ठनिभः श्रुते घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्षामेतां पठे नित्यं शौरिर्नाम बलैर्युतम् सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः। श्रीनारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः सनश्चरस्येमं चकारस्तवमुत्तमम् शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखी कण्ठनिभः श्रुते घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्षामेतां पठे नित्यं शौरिर्नाम बलैर्युतम् सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः। इति श्री शनिरक्षास्तवः श्री शनैश्चरार्पणमस्तु। ओम श्री शनैश्चराय नमः।